दशमस्कन्धः अथ सप्तविंशोऽध्यायः 27 chapter रागं कानडा। श्रीशुक उवाच गोवर्धने धृते शैल आसाराद् रक्षिते व्रजे गोलोकादाव्रजत् कृष्णम् सुरभिः शक्र एव च तिरिक्तौपसङ्गम्य व्रीडितकृतहेन नः पस्पर्शपादयोरेण किरीटेन अर्कवर्चसा दृष्टस्तुतानुभावोऽस्य कृष्णस्य अमिततेजसः नष्टस्त्रिलोके शमदः इन्द्र आह कृताञ्जलिः इन्द्र उवाच विशुद्धसत्त्वं तव धामशात् तपोमयं त्वस्तरजस्तमस्कम् मायामयोऽयं गुणसम्प्रवाहः न विद्यते ते अग्रहणानुबन्धः कुतो नु तद्धेवत ईश तत्कृता लोभादयो ये अबुधलिङ्गभावाः तथापि दण्डं भगवान् विभक्ति धर्मस्य गुप्त्यै खल निग्रहाय पिता गुरुस्तुं जगदामतीश्वा दुरत्ययकालमुक्तः हिताय स्वेच्छादनुभिः समीहसे मानं विदुन्वन् जगदीशमानिना हे मद्विदाज्ञा जगदीशमानिनः त्वामीक्ष्य काले अभयमाशु तन्मदम् हित्वार्यमार्गं प्रभजन्त्यपस्पया इहा कलानामपि तेऽनुशासनम् सत्वं ममैश्वर्यमदभ्युतस्य कृताग्रसस्ते अविदुषप्रभावम् क्षन्तुं प्रबोधार्हसि मूढचेतसः मैवं पुनर्भूत्मतिरीश मे असति तवावतारोऽयं मदोक्षद इह स्वयंवराणामुरुभारजन्मनाय चमूपतीनाम् अभवाय देव भवाय युष्मच्छरणानुवर्तिना नमस्तुभ्यं भगवते पुरुषाय महात्मने वासुदेवाय कृष्णाय सात्वतापतये नमः सच्छन्दोपाददेहाय विशुद्धज्ञानमूर्तये सर्वस्मै सर्वबीजाय सर्वभूतात्मने नमः मयेदं भगवन् गोष्ठ नाशाय सारवायुभिः चेष्टितं जगते यज्ञे मानिना तीव्रमन्युना त्वयेषानुगृहीतोऽस्मि रस्तस्तम्भो वृथाद्युमः ईश्वरं गुरुमात्मानं त्वामहं शरणं गतः श्रीशुक उवाच एवं संकीर्तितः कृष्णः मघो नामजमानमुं मेघगम्भीरया वाचा प्रहसन्निदमब्रवीत् श्रीभगवानुवाच मया ते कार्यमघवन्मामखभङ्गोऽनुगृह्णता वदनुस्मृतये नित्यं मत्तस्य इन्द्रश्रियावृशं मामैश्वर्य श्रीमदान्तः दण्डपानं न पश्यति तं भ्रंशयामि सम्पद्यः यस्य च इच्छाम्यनुग्रहम् गम्यतां चक्रभद्रं वः क्रियतामेनुशासनम् स्थीयतां स्वाधिकारेषु युक्तैव स्तम्भवर्जितैः अताः सुरभिः कृष्णम् अभिवन्द्य मनस्विनी स्वसन्तानैरुपामन्त्य गोपरूपिणमीश्वरम् सुरभिरुवाच कृष्ण कृष्ण महायोगिन् विश्वात्मन् विश्वसम्भव भवता लोकनाथेन सनाथा वयमच्युता त्वं नः परमकं देवं त्वं न इन्द्रो जगद्पते भवाय भव गोविप्र देवानां ये च साधवः इन्द्रं न हत्वामभिषेष्यामः ब्रह्मणा नोदिता वयम् अवतीर्णोऽसि विश्वात्मन् भूमेर्भारापनुत्तये श्रीशुक उवाच एवं कृष्णमुपामन्त्य सुरभिः पयतात्मनः जलैः आकाशगङ्गाया ऐरावतकरोद्धृतैः इन्द्रसुरश्रिभिः साकं नोदितो देवमातृभिः अभ्यसिञ्चत दाशार्हं गोविन्द इति चाभ्यदायात् इन्द्रसुरश्रिभिः साकं नोदितो देवमातृभिः अभ्यसिञ्चत दाशार्हं गोविन्द इति चाभ्यदायात् सर्वत्र गोविन्द नाम संकीर्तनं गोविन्दा गोविन्द गोवर्धन गिरिधर लाल की जय तत्र आगतास्तुं गुरुनारदादयो गन्धर्व विद्याधर सिद्धचारणागाय जगर्यशो लोकमलापहं हरेः सुराङ्गना सन्नऋतुर्मुदान्विताः
तं दुष्टुर्देवनिकायकेतवः यवाकिरंश्चाद्भुत पुष्पवृष्टिभिः लोकापरां निर्विधिम् आप्नुवत्रयो गावत्तदा गामनयन् पयोधूता नानारसौगासरितः वृक्षा आसन् मधुश्रवाः अकृष्टपच्यौषधयः गिरयो बिभ्रदुन्मनीयेन कृष्णे अभिषिक्तयेतानि सत्त्वानि कुरु नन्दन निर्वैराण्य भवन्तात् क्रूरानपि निसर्गतः इति गोकुलपतिं गोविन्दम् अभिषिच्य सह अनुज्ञातो ययौ शक्रः ऋतो देवादिभिर्दिवम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे इन्द्रस्तुतिर्नाम सप्तविंशोऽध्यायः। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।